श्रीगणेशाय नमः। अथ श्री देवी कूष्माण्डा स्तोत्रम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ध्यानं वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढामष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा त्वं हि कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी त्वं हि कूष्माण्डे प्रणमाम्यहं। हसरै मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरी नेत्रेथ हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ध्यानं वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढामष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा त्वं हि कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी त्वं हि कूष्माण्डे प्रणमाम्यहं। हसरै मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरी नेत्रेथ हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिगदिक्षु सर्वत्रैव कुं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ध्यानं वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढामष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी। जयदा धनदा त्वं हि कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी त्वं हि कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डा भवनाशिनी। हसलकरी नेत्रेथ हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिगदिक्षु सर्वत्रैव कुं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ध्यानं वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढामष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी। जयदा धनदा त्वं हि कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी त्वं हि कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डा भवनाशिनी। हसलकरी नेत्रेथ हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिगदिक्षु सर्वत्रैव। कुं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ध्यानं वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढामष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी। जयदा धनदा त्वं हि कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी त्वं हि कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डा भवनाशिनी। हसलकरी नेत्रेथ हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कुं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ध्यानं वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढामष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी। जयदा धनदा त्वं हि कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी त्वं हि कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डा भवनाशिनी। हसलकरी नेत्रेथ हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कुं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ध्यानं वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढामष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा त्वं हि कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी त्वं हि कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरी नेत्रेथ हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ध्यानं वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढामष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा त्वं हि कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी त्वं हि कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरी नेत्रेथ हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ध्यानं वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढामष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी। जयदा धनदा त्वं हि कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी त्वं हि कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डा भवनाशिनी। हसलकरी नेत्रेथ हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ध्यानं वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढामष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी। जयदा धनदा त्वं हि कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी त्वं हि कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डा भवनाशिनी। हसलकरी नेत्रेथ हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ध्यानं वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढामष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा त्वं हि कूष्माण्डे प्रणमाम्यहं जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी त्वं हि कूष्माण्डे प्रणमाम्यहं हसरै मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरी नेत्रेथ हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु।